व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति मुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति मुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य चतुर्थपादस्य एव सर्वैकदेशसङ्ख्यातपुण्याच्चरात्रेः अन्नोन्न एतेभ्यः अनसन्तान्नपुंसकाच्छन्दसि बहुव्रीहौ सख्यक्षणो स्वाङ्गात् शच द्वित्रिभ्यां शमूर्ध्नः इत्येतेषां सूत्राणां व्याख्यानं जायमानं वर्तते। तत्रादौ प्रथमं सूत्रमस्ति सर्वैकदेशसङ्ख्यातपुण्याच्चरात्रेः। एतस्य सूत्रस्य विषये काशिका ग्रंथे विचारितमस्ति यत् तत्र सर्व एकादेश संख्यात पुण्य शब्दात् एवं प्रभृतिभ्यः सर्व एकदेश संख्यात पुण्य इति शब्देभ्यः परः यः रात्रि शब्दः भवति समासे तत्पुरुष समासे तदा तत्र समासान्तः अच प्रत्ययः भवति। अत्र सर्वैकदेश संख्यात पुण्याच्च रात्रि इत्यत्र चकारोऽपि कृतः वर्तते। तो चकारात् संख्यादेः अव्ययादेश्चापि ग्रहणं भवति। अत्र आहर्ग्रहणं विद्यते। तत् किमर्थम् इति विषये अत्र कथयति काशिकाकारः। आहर्ग्रहणं द्वन्द्वार्थं वर्तते। यथा अहश्च रात्रिश्च अनयोः समाहारः अहोरात्रः भवति। अत्र अनेन सूत्रेण अत्र अच प्रत्ययः भवति समासान्तः। एवं अत्र पुंस्त्वं जायते। रात्राह्नः पुंसि इति सूत्रं वर्तते। एवमेव सर्वरात्रः सर्वा चासौ रात्रिः इति सर्वरात्रः इति भवति। अत्र एकदेश समासः सर्वदेश तत्र एकदेश समासः एकदेश समासः यथा रात्रेः पूर्वम् इति पूर्वरात्रः तत्र एकदेश समासः भवति। एकदेश इत्यनेन एकदेश समासस्य ग्रहणं भवति। तेन रात्रेः पूर्वम् इत्यत्र पूर्वं समासः भवति। सूत्रमस्ति अत्र एकदेश तत्पुरुष विधायकं सूत्रं यः अत्र एकदेश समासं विदधाति। तच्च सूत्रमस्ति
कथयामि तावत्। अत्र पूर्वापराधरोत्तर मेघदेशनैकाधिकरणे इति सूत्रं वर्तते। तेन सूत्रेण अत्र समासः जायते। पूर्वं रात्रेः इति पूर्वरात्रः, अपरं रात्रेः इति अपररात्रः, पूर्वापराधरोत्तर मेघदेशनैकाधिकरणे इति सूत्रेण अत्र समासः जायते। तो एवं अत्र रात्रान्तः शब्दः अत्र एकदेशीपूर्वकः अत्र वर्तते। अग्रे तावत् संख्याता रात्रिः इति संख्याता रात्रः अत्रापि। अत्र संख्यात इति शब्दस्य रात्रिशब्देन सह कर्मधारे समासः विधायकं सूत्रं वर्तते विशेषणं विशेषेण बहुलम् इति सूत्रेण। एवं पुण्यरात्रः इति शब्दोऽपि भवति। पुण्यारात्रिः इति पुण्यरात्रिः अत्र विशेषणं विशेषेण बहुलं सूत्रेण समासः भवति। संख्याव्ययादेः अत्र चकारात् यथा पूर्वमुक्तमासीत् पुण्याच्च इति चकारः वर्तते, तेन संख्यादिः यः वर्तते अव्ययादिः यः वर्तते रात्रिशब्दः तत्रापि समासः भवति। द्वे रात्रि समाहृते इति द्विरात्रः, त्रयाणां तिसॄणां रात्रीणां समाहारः इति त्रिरात्रः। एवं रूपेण अतिक्रांतो रात्रिम् इति अतिरात्रः। एवमेव निर्गता रात्रिः, निर्गता चासौ रात्रिः इति निरात्रः। एवं एते प्रयोगाः अत्र एतस्य अत्र कथिताः वर्तन्ते काशिकाग्रन्थे। भाष्यकारः यद्यपि अत्र अधिकं न विचारयति, तथापि तत्र यन्मुख्यं प्रतिपाद्यं वर्तते तत् प्रतिपादयति। अत्र भाष्यकारः तत्र अहर् शब्दस्य विषये चिन्तयति। कहते अहर्ग्रहणं द्वन्द्वार्थम्। अत्र अहर्ग्रहणं यद् वर्तते तत्र अहर् शब्दस्य रात्रिशब्देन सह द्वन्द्वसमासः भवति। अहश्च रात्रिश्च अनयोः समाहारः तत्र अहोरात्रम् इति वर्तते। अहर्ग्रहणं द्वन्द्वार्थम्, अहर्ग्रहणं द्वन्द्वार्थं द्रष्टव्यम्। किमुच्यते द्वन्द्वार्थमिति न पुनः तत्पुरुषार्थमिति स्यात्। तत्पुरुषार्थमिति स्यात्, द्वन्द्वार्थं भवान् कथं कथयति? उच्यते तत्पुरुषाभावात्। अहर् दिवं क्षमताम् अहोरात्रम् इत्यत्र तत्पुरुष समासः संभवः नास्ति। अतएव अत्र द्वन्द्व समासस्य चर्चा कृता भगवता भाष्यकारेण। न हि रात्र्यन्दा अहरादिः तत्पुरुषः अस्ति इति सम्यक्तया व्याख्यातवान् भगवान् भाष्यकारः। अग्रे तावत् सूत्रं वर्तते अह्नोह्न एतेभ्यः। एतस्य सूत्रस्य विषये अत्र काशिकाकारः समादधाति यत् राजा सखिभ्यश्च इति वक्ष्यति। तस्मिन् परभूते अहन् इत्येतस्य अहन् इत्ययमादेशः भवति एतेभ्यः उत्तरस्य। अर्थात एतस्य तात्पर्यम् आयाति यत् राजा सखिभ्यश्च इति सूत्र विषये अत्र एतस्य विषये पूर्व अग्रे तत्र प्रतिपादनं भविष्यति। तस्मिन् परभृते अर्थात अहन् इत्येतस्य अह्न इति अयम् आदेशः भवति। अह्नो अह्न एतेभ्यः। एतेभ्यः अर्थात संख्याव्ययादयः। संख्याव्ययादयः ये शब्दाः तत्र सन्ति, तत्र यदा अहन् इति शब्दस्य शब्देन सह यत्र कुत्रचित् समासः भवति तत्र अहन् इत्यस्य स्थाने अह्नो इति अयम् आदेशः भवति इति तात्पर्यं वर्तते। पूर्वं तत्र संख्याव्यया संज्ञा दूराधिक संख्या संख्ये इति सूत्रेण समास विषये चिंता जाता। तो संख्याव्यादयः प्रक्रांताः सर्वनाम्नः अत्र प्रत्यवमृश्यन्ते। सामर्थ्याच्च अह शब्दः पूर्वत्वेन नाश्रीयते। अर्थात अत्र
परत्वेन अहं शब्द से स्थिति भवति, पूर्वत्वेन संख्याव्ययादीनां भवति, अतः तेषां परिशिष्टानाम् अत्र ग्रहणं भवति। नहि अह शब्दात् परः अह शब्दः सम्भवति, अर्थात अह शब्दात् परः अह शब्दस्य स्थितिर्न भवितुमर्हति तथा प्रयोगाभावात्। अतः संख्याव्ययादीनामेव पूर्वत्वम् अह शब्दस्य उत्तरपदत्वेन स्वीकरणं भवितुमर्हति। एतद्विषये विचारः प्रवर्तते। नहि अह शब्दात् परः अह शब्दः सम्भवति, अतः यत्र संख्यायाः तावत् उदाहरणम् अत्र वर्तते। द्वयोः अह्नोर्भवः द्व्यह्नः, अत्र द्वयोः अह्नोर्भवः इति विग्रहे अत्र द्विगुसमासः, अनन्तरं तत्र अत्र भवार्थे अत्र प्रत्ययः, अहन् शब्दस्य स्थाने अत्र अह्न इति आदेशः भवति अनेन सूत्रेण। एवं त्रिषु अहस्सु भवः इति त्र्यह्नः, एवं अव्ययात् अहः अतिक्रान्ता अत्यह्नः, निर्गतः अह्नः इति निरह्नः, एवमेव सर्वाह्नः इत्यपि भवति पूर्वाह्नः, सर्वं च तद् अहः इति सर्वाह्नः, एवं पूर्वं च तद् अहः इति पूर्वाह्नः, अपराह्नः, संयता एवं संख्याताह्नः, एते सर्वे प्रयोगाः अत्र साधिताः वर्तन्ते। अत्र समासः भवति संख्याव्यया संज्ञा गुराधिक संख्या संख्ये इति सूत्रेण। पुण्य शब्दात् प्रतिषेधं वक्ष्यते। पुण्य शब्दात् भी तत्र यः अन्नः शब्दः वर्तते तत्र तस्य प्रतिषेधः करणीयः। एवं एतत्सूत्रस्य विषये व्याख्यानम् अत्र विहितमस्ति तत्र काशिकादृष्ट्या। अधुना अत्र विचार्यते भाष्यकारः किं अत्र प्रतिपादयति। भाष्यकारः कथयति अह्नोह्न वचनानर्थक्यं चाह्नष्टकोः नियम वचनात्। अह्नष्टकोः अत्र ट प्रत्ययस्य ख प्रत्ययस्य निम्बचनात् अत्र अहन् शब्दस्य स्थाने अह्न इति यत् विधानं वर्तते तत् अनर्थकमस्ति। अह्नः अह्नवचनम् अनर्थकं। किं कारणम्? अह्नष्टकोर् नियम वचनात्। यदा अह्नष्टकोरेव इति नियमार्थं तत्र भवति, तत्र अह्नष्टकोरेव इति यत् सूत्रं वर्तते तत्सूत्रं कथयति तत्र दृष्ट्वा वदामि तावत्। तत्र उक्तमस्ति अर्थात् अह्नः टी लोपः कुत्र भवति? ट प्रत्यये ख प्रत्यये परे एव टी लोपः भवति, अन्यत्र न भवति इति एतत् सूत्रस्य तात्पर्यं वर्तते। अर्थात् ट ख इति प्रत्ययोः परयोरेव टी इति अत्र टिलोपः भवति इत्युक्तं वर्तते। अतः अन्यत्र न भवितुमर्हति टिलोपः। एतदर्थमेव एतत्सूत्रस्य तात्पर्यम् अत्र उच्यते। अत्र नागे तत्र कैयटः कथयति अह्न एतेभ्यः इत्येतावत् सूत्रम् अच विधानार्थं कर्तव्यम्। टच अचोः अत्र विशेषाभावात्, रत्राह्नः पुंसि इति वचनात् स्त्रियां वृत्त्यभावात्, तत्र अह्नः टखोरेव इति नियमात् टिलोपाभावात् अल्लोपेन पूर्वाणादयः शब्दाः सिद्धाः भवन्ति।
अर्थ अन्नः अहनः अन्नः अन्न इति आदेश विधानस्य आवश्यकता नास्ति इत्येवं रूपेण भाष्यकारः एतत् सूत्रम् अत्र प्रत्याख्यातवान् इति कथ्यते। अत्र किंचित कथनं नागेशभट्टस्यापि वर्तते। नागेशभट्टः कथयति अत्र यत् कथनं वर्तते कैयटस्य यत् रात्राह्नाः पुंसि इति वचनात् स्त्रियाम् अत्र अहन् शब्दस्य वृत्तिः न भवति, स्त्रियां वृत्त्यभावात् तत्र अन्नष्टको रेव इति नियमात् टिलोपाभावात् अत्र अल्लोपो न हि सूत्रेण अकारस्य लोपेन पूर्वाण्यादयः शब्दाः सिद्धाः भविष्यन्ति, अतः अहनः अहन्नादेश विधानस्य आवश्यकता नास्ति इति रीत्या एतस्य खण्डनं भवति इति कथनस्य आशयः। अत्र विषये उच्यते रात्राह्नः इत्यस्य रात्राह्न शब्द घटित समास मात्रार्थ निमित्त लिंगस्य अंतरंगस्य सार्वत्रिकस्य च बाधेन उपपत्तौ बहिर्भूत तद्धितार्थ निमित्त लिंग बाधकत्वे न किमपि प्रमाणं वर्तते, तथापि तत्र ङीप अभाव एव उपसर्जनत्वात् इति कथनस्य आशयः। पुण्याहम् इत्यत्र उत्तमायिकाभ्याञ्च इति निषेधात् अत्र न भवति, तत्र अन्नादि आदेशः विशेषाभाव एव। पुण्यसुदिनाभ्याम् अन्नः क्लीवत्वस्य सत्त्वाच्च सर्वैकदेह संख्याताभ्य पूर्वपदस्य तु रात्राह्नः इति वचनात् स्त्रीत्वमेव नास्ति इति कस्यचित् कथनं वर्तते। अन्ये तु कथयन्ति सति उपस्थित रात्राह्नान् शब्दार्थ विशेषत्व प्राप्त लिंगस्यैव बाधा स्यात्, न तु बहिर्भूत समाहार विशेषत्व प्राप्तस्य इत्येवम् उक्तम्। अत्र अंतरंग न्यायस्य अप्राप्तिः वर्तते इति तद्धितार्थ जिगुरपि न स्त्रीलिंगः इति कैयटस्य आशयः। स्वकीयम् आशयम् अत्र नागेशः कथयति परे तु सूत्रमतेऽपि अस्य टजपवाद अजह्नादेशो भय विधायकत्वमेव समासान्तः इत्यनुवृत्ति विभक्ति विपरिणामे मानाभावात् नियमस्मरण मूलकं सूत्रम् इत्युभयोरावश्यकम् अच प्रकरण स्मरण मूलकत्वाचादिकं त्वया कल्प्यं टजदो द्वयो इत्यादि कैयटस्तु स्वरूप निरूपणात् निरूपणपराः इत्याहुः। तात्पर्यम् इदं वर्तते अत्र टच प्रत्ययम् अच प्रत्ययं प्रबाध्य अत्र अह्नः इत्यपि आदेशः भवति, तत्र अच समासान्त स्वरूपं तस्य भवति इति मत्वा अत्र विचारः संजायते। अतः एतत् सूत्रस्य प्रत्याख्यानं न भवति, अपि तु तत्र अह्नः इति आदेश इत्यस्य तात्पर्यम् अत्र अच समासान्तः भवति। असमासान्ते सति अत्र टिलोपाभावः, यतोहि टिलोपः न भवति। कथमिति चेत् अत्र ट ख इति प्रत्यययोः परयोरेव अन्नष्टको रेव इति नियमात् टिलोपः भवति। टिलोपभावात् अल्लोपन इति सूत्रेण तत्र उपधाभूतस्य अकारस्य अनः अकारस्य लोपे सति अन्नः इति रूपं जायते अचि समासान्त प्रत्यये सति इति तात्पर्यम् आयाति एतस्य। अग्रे तावत् सूत्रं वर्तते अनसन्तान् नपुंसकात् छन्दसि। एतस्य सूत्रस्य विषये काशिकाकारः अत्र विचारयति। काशिकाकारः कथयति यत् अत्र अन्नन्तात् असन्तात् नपुंसकलिंगात् तत्पुरुषात् टच समासान्त प्रत्ययः भवति छन्दस विषये। यः शब्दः अन्नन्तः भवति असन्तः भवति नपुंसकलिंगे च वर्तमानो भवति, तस्मात् तत्पुरुष समस्तात् अन्नन्तात् असन्तात् शब्दात्
टच समासांत प्रत्यय भवति छंदसि विषये यथा हस्तिचर्म, हस्तिचर्मे स्थिचर्मे जुहोति। तो हस्तिनः चर्म इति हस्तिचर्म, अत्र तत्पुरुष समासः अन्नन्तसम् अत्र शब्दः वर्तते हस्तिचर्मन् इति। अत्र टच प्रत्ययः भवति, टच प्रत्यय अत्र टी लोपे सति हस्तिचर्म इति भवति, तत्र सप्तम्यां हस्तिचर्मे इति भवति। एवं ऋषभचर्म चर्मे अभिषिच्यते इत्यपि तत्र जायते। एवं असन्तस्य यः देवानां छन्दांसि इति देवछन्दस् इति शब्दः वर्तते, देवछन्दसानि। तो अत्रापि टच प्रत्ययः भवति। तो टच प्रत्यय अत्र टीलोप विधायकं केवल सूत्रं नास्ति, तत्र तु अन्नन्त विषये तु नस्तदिते इति सूत्रं वर्तते टीलोप विधायकम्, अतः अत्र टीलोपः न भवति। फलतः अत्र टच प्रत्यये सति छन्दस्कारः तत्र टच अकारे एव सम्मिल्यते, बहुत्वविवक्षयां देवछन्दसानि इति जायते। एवं मनुष्य छान्दसम् इत्यपि भवति। अनसन्तात् इति किमर्थम् उक्तम्? अत्र बिल्वदारु, बिल्वस्य दारु, बिल्वदारु अत्र यद्यपि नपुंसकलिङ्गत्वं वर्तते किन्तु असन्तं नास्ति, उकारान्तः अयं शब्दः, अस्माद् हेतुः अत्र टच प्रत्ययः न भवति। नपुंसकादिति किं? सुरत्रामाणं पृथिवीं द्यामनेहसम्। तो अत्र द्यामनेहसम् इति तो सूत्रामाणं पृथिवीम्, अत्र सूत्रामण इति शब्दः वर्तते। अत्र नपुंसकलिङ्गशब्दः अयं नास्ति, अस्माद् हेतुः अत्र न भवति। अनसन्नन्तान् नपुंसकात् छन्दसि वा वचनम् अत्र करणीयम्। ब्रह्मसाम देवच्छन्दः, ब्रह्मसाम देवच्छन्दसम्, अत्र उभयं भवति। कदाचित् भवति वैकल्पिकी प्रवृत्ति भवति, एवं रूपेण काशिका ग्रन्थे सूत्रमेतद् व्याख्यातम्। अत्र विचारः भवति भाष्यदृष्टा। भाष्यकारः किं कथयति? भाष्यकारः केवलं तदेव वार्तिकम् उपस्थापयति यत् अन्नन्तात् सन्नन्तात् तत्र नपुंसकात् यः टच प्रत्ययः भवति छन्दसि विषये सः विकल्पे न भवति, तेन ब्रह्मसामम् इत्यपि भवति, ब्रह्मसाम इत्यपि भवति। यदा टच प्रत्ययः जायते तदा ब्रह्मसामम् इति भवति, यदा टच प्रत्ययः न भवति तदा ब्रह्मसाम इति भवति। एवमेव यदा टच प्रत्ययः भवति तत्र असन्तात् तदा देवछन्दसम् भवति, यदा न भवति टच प्रत्ययः तदा देवछन्दः भवति। तो एवं एतस्य सूत्र विषये विचारः अत्र जातः। अग्रे तावत् सूत्रं वर्तते बहुव्रीहौ सत्यक्षणो स्वांगात् शच। बहुव्रीहि समास विषये एतत् सूत्रमस्ति। एतत् सूत्रम् अत्र प्रतिपादयति यत् काशिकाकारः एतस्य व्याख्यानं सम्यक्तया ददाति। सः कथयति स्वांगवाची यः अत्र सक्थि शब्दः वर्तते, अक्षि शब्दः वर्तते। तो स्वांगवाची इत्युक्ते मनुष्यांगवाची यः सक्थि शब्दः, यः अक्षि शब्दः, तदन्तः यः बहुव्रीहि समासः। तस्मात् बहुव्रीहेः बहुव्रीहि समस्तात् सक्थ्यन्तात् अक्ष्यन्तात् शब्दात् अत्र शच समासान्त प्रत्ययः भवति। अतएव अत्र प्रतिपादयति काशिकाकारः स्वांगवाची यः सक्थि शब्दः अक्षि शब्दश्च तदन्तात् बहुव्रीहेः शच प्रत्ययो भवति समासान्तः। अयम् अर्थः विप्रेतः। अत्र कः अर्थः अत्र भवति तस्य? उच्यते सूत्रे तु दुश्लिष्ट विभक्तीनि पदानि। सूत्रे तत्र यदुक्तमस्ति तत् सूत्रे दुश्लिष्ट विभक्तीनि पदानि सन्ति। दीर्घं सक्थि यस्य सः दीर्घसक्तः, कल्याणे अक्षिणि यस्य सः कल्याणाक्षः, लोहिते अक्षिणि यस्य लोहिताक्षः, विशाले अक्षिणि यस्य सो विशालाक्षः। अत्र सर्वत्र बहुव्रीहि समासः। अनेन सूत्रेण शच प्रत्ययः समासान्तः भवति। अत्र यस्येत् निकारस्य लोपे कृते अत्र
दीर्घसक्थः कल्याणाक्षः लोहिताक्षः विशालाक्षः एते प्रयोगाः सिद्ध्यन्ति। बहुव्रीहौ इति किम्? बहुव्रीहि समासः अत्र कथम् उक्तं? केवलं समासे इति स्यात्। अत्र सूत्रस्वरूपं भवेत् यत् समासे सत्यक्षणो स्वाङ्गाश्च तदा सर्वत्र स्यात्, किन्तु दोषः कुत्र स्यात्? अत्र परमशक्ति परमाक्षि इत्यत्र यत्र कर्मधारय समासः तत्र दोषः स्यात्। अतः अत्र परमशक्ति इति प्रयोगस्य परमाक्षि इति प्रयोगस्य सिद्धिः न भवितुमर्हति इति कृत्वा अत्र बहुव्रीहौ इति कथनं वर्तते। सत्यक्षणो रीति किम्? सत्यक्षणो शब्दाभ्यामेव शच प्रत्ययः उच्यते। दीर्घजानुः सुबाहुः, अत्र स्वाङ्गवाची, अत्र जानु शब्दः बाहु शब्दः भवति, किन्तु अत्र सत्यक्ष शब्दौ एतौ न भवतः इति कृत्वा अत्र न भवति। दीर्घजानु सुबाहु इत्यत्र न शच प्रत्ययः। स्वाङ्गात् इति किम्? दीर्घशक्तिशकटं स्थूलाक्षिरिक्षु। अत्र अक्षिशब्दः शक्तिशब्दः शकटाङ्गवाची वर्तते, प्राण्यङ्गवाची नास्ति इति कृत्वा अत्र न भवति। टचि प्रकृते शच ग्रहणं स्वरार्थम्। अत्र प्रश्नः भवति, यतोहि अत्र प्रकरणं टच प्रत्ययस्य वर्तते, अतः टच प्रत्ययः स्यात्। कथं टच प्रत्ययस्य प्रसङ्गः वर्तते अत्र? अत्र टच प्रसङ्गस्य प्रसङ्गः एतत् अर्थ वर्तते यत् अत्र एकं सूत्रं वर्तते, राजाः सखिभ्यश्टच। तो राजाः सखिभ्यश्टच इत्यस्मात् सूत्रात् एतेषु सूत्रेषु टच इत्यस्य अनुवृत्तिर्भवति। बहुव्रीहौ सख्तिषणौ स्वाङ्गाश्च इत्यतः पूर्वं गिरेशसेनकस्य इति सूत्रं यावत् टच प्रत्ययस्य अनुवृत्तिर्भवति तथैव टच प्रत्ययः सर्वत्र भवति। तत्रापि टच प्रत्यय सत्यपि एते प्रयोगाः सिद्धाः स्युः, पुनः अत्र शच प्रत्ययस्य कथनस्य का आवश्यकता इति प्रश्नः भवति। उच्यते टच प्रकृते षड् ग्रहणं स्वरार्थम्। अत्र स्वरार्थं वर्तते। अपि च अत्र यदा शच प्रत्ययः भवति तदा शित्वात् अत्र गीप प्रत्ययो भवति षित् गौरादिभ्यस्य सूत्रेण। अतएव चक्रशक्ति स्त्री दीर्घशक्ति स्त्री सक्थं चाक्रान्तात् इति विभाषया उत्तरपदस्य उदात्तता विधीयते सक्थं चाक्रान्तात् इति सूत्रेण। यत् तत्र यस्मिन् पक्षे नास्ति उदात्तत्वं तत्र ङीपि सति उदात्त निवृत्ति स्वरस्य अभावात् अनुदात्तः श्रूयोत् ङीषितु सर्वत्र उदात्तः सिद्धः भवति। एतदर्थम् अत्र कृतं वर्तते। बहुव्रीहि ग्रहणम् आपाद परिसमाप्तेः अनुवर्तते, अर्थात् पाद समाप्ति पर्यन्तम् अत्र एतस्मात् सूत्रात् बहुव्रीहि इत्यस्य अनुवृत्तिर्भवति इत्येव रूपेण काशिकाकारः एतत् सूत्रं व्याख्यातवान्। अत्र भाष्यकारः एतत् सूत्रविषये किं कथयति वदामस्तावत्। किमर्थं शच प्रत्ययान्तरं विधीयते? न टच प्रकृतः सह अनुवर्तिष्यते। टच प्रत्ययस्य अनुवृत्तिस्य सर्वेपि प्रयोगाः सिद्धाः स्युः। किमर्थ अतिरिक्ततया शच इति प्रत्ययस्य कथनं वर्तते? एतस्य विषये भाष्यकारः कथयति। अथ उत्तरं पठति। शचि प्रत्ययान्तरकरणम् अनन्तोदात्तार्थम्। अत्र टच इत्यस्थाने शच प्रत्ययस्य यद्विधानं वर्तते तत् किमर्थं? शचि प्रत्ययान्तरं क्रियते किं प्रयोजनम्? अनन्तोदात्तार्थम्, अर्थात् अंत मध्योदात्तता स्यात्, अन्तः उदात्तः न भवेत्। अनन्तोदात्तार्थम् अनन्तोदात्तः प्रयोजयन्ति चक्रशक्तं चक्रशक्ति। यथा अत्र उक्तं वर्तते सक्थं चाक्रान्तात् इति सूत्रेण अत्र वैकल्पिकः अन्तोदात्तता विधीयते। तत्र अन्तोदात्तात् यदा ङीप् प्रत्ययः भवति ङीष प्रत्ययः भवति तदा तत्र विशेषः भवति। ङीप् प्रत्यये उदात्त निवृत्ति स्वरेण अन्तोदात्तता जायते। यदा पूर्वप्रकृति स्वरेण अनुदात्तत्वं तदा ङीषि सति उकारस्य उदात्तत्वं भवति। ङीपितु सति अनुदात्तः ईकारः भवति इत्येव रूपेण अत्र प्रतिपादितम्। यत् कथितमस्ति चक्रशक्ति इति, अत्र चक्रशक्ति इति यः प्रयोगः
तस्य विषयते अयुक्तो अयं पाठः अत्र हि आक्रांतादिति विकल्प निषेधात् चित्वात् नित्येन अंतोदात्तत्वं भाव्यं तस्मात् गौरशक्ति इत्यंतोदात्तत्वाभाव पक्ष एव अत्र उदाहरणत्वेन स्वीकरणीयः इति अपरः पक्षः अत्र कैयटेन उपस्थापितः। कैयटमते भाष्ये चक्रशक्ति इत्यस्य स्थाने तत्र गौरशक्ति इति प्रयोगः करणीयः इति कथनस्य आशयः। किन्तु नागेशभट्टः अत्र कथयति चक्रशक्ति इति भाष्ये पाठः तत्र वञ्चु प्रलम्भने इत्यस्य निष्ठायां रूपं कृते सति इत्थं भवति। अत्र इत्थं तत्र विचारः उभयोः वर्तते। एतस्मिन् विषये अत्र न कश्चन दोषः इति मन्ये। द्विप्रभ्यां षमूर्धनः अत्र किमर्थं मूर्धनः एवं क्षमतां तत्र द्वित्रिभ्यां षमूर्धनः इति यत् सूत्रं वर्तते एतस्य सूत्रस्य व्याख्यानं काशिकाकारः विदधाति। द्वित्रिभ्यां परः यः मूर्धन शब्दः तदन्तात् बहुव्रीहि ष प्रत्ययः समासान्तः भवति। यदा द्वे मूर्धनि यस्य एवं भूतः यः अत्र बहुव्रीहि समासः अत्र ष प्रत्यये सति टिलोपे कृते सति द्विमूर्धः एवं त्रिमूर्धः इति प्रयोगः सिद्ध्यति। इत्थं द्वित्रिभ्याम् इति किम् उच्चैर्मूर्धः अत्र न भवति प्रयोगः अतएव एतत्र न भवेत् इति कृत्वा अत्र उच्चैः मूर्धः इत्यत्र ष प्रत्ययः एतदर्थम् अत्र द्वित्रिभ्याम् इत्येव कथितं वर्तते। किमर्थं मूर्धनः यः षः प्रत्यान्तरं क्रियते अत्रापि षच् प्रत्ययः एव स्यात्। न षच् प्रकृतः सः अनुवर्तिष्यते। तर्हि षच् प्रत्यये सतेपि कारणीमित्थम् अस्ति। षच् प्रत्ययः क्रियताम् अथवा ष प्रत्ययो वा तो स्वरे न कश्चित् भेदः भवति। अन्तोदात्तता उभयत्र भवति। पुनः अत्र षग्रहणं किमर्थम् इति प्रश्नः भवति। तत्र उच्यते मूर्धनश्च षवचनम्। अत्र मूर्धन शब्दात् अत्र षवचनं भवति। किमर्थम्? अनन्तोदात्तार्थम्। अनन्तोदात्तता यथा स्यात्। कथम् अनन्तोदात्ता भवति द्विमूर्धः त्रिमूर्धः इत्यत्र एतस्य विषये कैयटः प्रतिपादयति। यदा अत्र षच् प्रत्ययः स्यात् तदा चित्वात् नित्यम् अन्तोदात्तता स्यात्। द्वित्रिभ्यां पादन् मूर्धसु बहुव्रीहौ इति तु विभाषान्तोदात्तत्वम्। यदा तदा समासान्त विधेय नित्यत्वात् द्विमूर्धः इति समासान्तत्वाभावः तदा सावकाशम्। शेतु सति समासान्त पक्षेपि पक्षे अन्तोदात्तत्वं भवति। पक्षे पूर्वपद प्रकृतिस्वरः भवति। द्वित्रिभ्यां पादमूर्धनसु बहुव्रीहौ इति सूत्रेण। तर्हि पूर्वपद प्रकृतिस्वर विधानार्थम् अत्र ष प्रत्ययः अत्र कृतः वर्तते न तु षच् प्रत्ययः। अन्यथा किं स्यात्? षच् प्रत्यये सति अन्तोदात्तता एव स्यात्। तत्र पूर्वपद प्रकृतिस्वरस्य विधानं न भवतु भवेत् इति एतस्य आशयः। तो एवं रूपेण भाष्यग्रन्थः अत्र व्याख्यातः भवति। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।